हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे। उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वजा, उत्तिष्ठ कमलाकान्ता त्रैलोक्यं मङ्गलं कुरु। कौसल्या सुप्रजा रामपूर्वा सन्ध्या प्रवर्तते, उत्तिष्ठ नरशार्दूला कर्तव्यं दैवमाह्निकम्। मङ्गलं भगवान् विष्णुर्मङ्गलं मधुसूदनः, मङ्गलं देवकी पुत्रो मङ्गलं गरुडध्वजः। तमद्भुतं बालकमम्बुजेक्षणं चतुर्भुजं शङ्खगदाद्युधायुधं, श्रीवत्सलक्ष्मीं गलशोभिकौस्तुभं पीताम्बरं सान्द्रपयोधसौभगम्। महार्हवैढूर्यकिरीटकुण्डलत्विषा परिष्वक्तसहस्रकुन्तलम्, उद्दामकाञ्चं गदकङ्कणादिभिर्विरोचमानं वसुदेव ऐक्षत। सविस्मयोत्फुल्लविलोचनो हरिं सुतं विलोक्यानकदुन्दुभिस्तदा, कृष्णावतारोत्सवसम्भ्रमोस्पृशन्मुदा द्विजेभ्यो युतमाप्लुतो गवाम्। अन्तःसरस्युर्बलेन पदे गृहीतो ग्राहेण यूथपतिरम्बुज अस्ता आर्तः, आहेदमादिपुरुषाखिललोकनाथा तीर्थश्रवश्रवणमङ्गलनामधेया। स्मृत्वा हरिस्तुमरणार्तिनमप्रमेया चक्रायुधः पतकराजभुजादिरूढः, चक्रेण नक्रवदनं विनिपाट्य तस्मात्हस्ते प्रगृह्य भगवान् कृपयोज्जहार। नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षशिरोरुबाहवे, सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। कौशेयपीतवसनामरविन्दनेत्रां पद्मद्वयाभयवरोद्यतपद्महस्ताम्, उद्यश्यताङ्कसदृशीं परमाङ्कसंस्थां ध्यायेद्विदीशनुतपादयुगां जनित्रीम्। यो विप्रलम्भविपरीतमतिप्रभूतानुवादान्निरस्य कृतवान् भुवि तत्त्ववादम्, सर्वेश्वरो हरिरिति प्रतिपादयन्तम् आनन्दतीर्थमुनिवर्यमहं नमामि। वन्दे विष्णुं नमामि श्रियमथ च भुवं ब्रह्मवायू च वन्दे, गायत्रीं भारतीं तामपि गरुडमनन्तं भजे रुद्रदेवम्। देवीं वन्दे सुपर्णीं महिपतिदयितां वारुणीमप्युमां ताम्, इन्द्रादीन् काममुख्यानपि सकलसुरांस्तद्गुरोन्मद्गुरुंश्च। यस्माद्ब्रह्मेन्द्ररुद्रादिदेवतानां श्रियोऽपि च, ज्ञानस्फूर्तिः सदा तस्मै हरये गुरवे नमः। वंशस्यादीन् सनकादीनुपासे दुर्वाससम्परतीर्थाख्यभिक्षम्, सत्यप्रज्ञं प्राज्ञतीर्थं मुनीन्द्रं पश्चाशिष्यावच्युतप्रेक्षमध्वो। वन्दे ऋषिकेशमथो नृसिंहं जनार्दनं चिन्तयधीरूपेन्द्रं, श्रीवामनं संस्मर विष्णुमेमि श्रीराममञ्चेहमदोक्षजं च। मिथ्यासिद्धान्तदुर्ध्वान्ता विध्वंसनविचक्षणः, जयतीर्थाख्यतरणिः भासतां नो हृदम्बरे। अर्थिकल्पितकल्पोऽयं प्रत्यर्थिगजकेसरी, व्यासतीर्थगुरुर्भूयादस्मदिष्टार्थसिद्धये। तपोविद्याविरक्त्यादिसद्गुणोघाकरानहं, वादिराजगुरून्वन्दे हयग्रीवदयाश्रयान्। पूज्याय राघवेन्द्राय सत्यधर्मरताय च, भजतां कल्पवृक्षाय नमतां कामधेनवे। अनवद्यात्मचारित्र्यं वादिखद्योतभास्करं, विद्यामान्यगुरुं वन्दे विद्याविद्योतभास्वरं। तपस्वाध्याय शुश्रूषा कृष्णपूजारतं मुनिं, विश्वेशमिष्टदं वन्दे परिर्वाट्चक्रवर्तिनं।
आपादमूलिपर्यन्तं गुरूणामाकृतिं स्मरेत् तेन विघ्नाः प्रणश्यन्ति सिद्ध्यन्ति च मनोरथाः। समुद्रवसने देवी पर्वतस्तनमण्डिते विष्णुपत्नी नमस्तुभ्यं पादस्पर्शं क्षमस्व मे विष्टापुत्रकपोत्सर्गम् अपराधं क्षमस्व मे। अहल्या द्रौपदी सीता तारामण्डोदरी तथा पञ्चकं नास्मरे नित्यं महापातकनाशनं कार्कोटकस्य नागस्य दमयन्त्या नळस्य च ऋतुपर्णस्य राजर्षेः कीर्तनं कलिनाशनं कीर्तनं पापनाशनं कीर्तनं पुण्यवर्धनं कीर्तनं हरिकीर्तनम्। अहं काशीं गमिष्यामि तत्रैव निवसाम्यहम् इति ब्रुवाणः सततं काशीवासफलं लभेत्। कपिलां दर्पणां भानुं भाग्यवन्तं च भूपतिम् आचार्यं अन्नदातारं प्रातः पश्येत् पतिव्रतां गोकर्णसहितो हिमवत्प्रयागो काश्मीरसोमेश्वरविष्णुपादाः श्रीरङ्गकेदार अनन्तकन्ये स्वामिन् कुरुक्षेत्र सदा नमस्ते। अयोध्या मथुरा माया काशी काञ्ची अवन्तिका पुरी द्वारावती चैव सप्तैते मोक्षदायकाः। आद्यं स्वयं व्यक्तमिदं विमानं रङ्गसंयुतं श्रीमुष्णं वेङ्कटाद्रिश्च शालग्रामश्च नैमिषं तोताद्रिः पुष्करं चैव नरनारायणाश्रमम्। अष्टोमे मूर्तयः सन्ति स्वयं व्यक्ता महीतले कावेरी विरजासेयं वैकुण्ठं रङ्गमन्दिरं स वासुदेवो रङ्गेशः प्रत्यक्षं परमं पदम्। अनन्तानन्तशयना पुराणपुरुषोत्तम रङ्गनाथ जगन्नाथ नाथ तुभ्यं नमो नमः। निर्मथ्योग्रभवार्णवे निजमनोभीष्टं दिशामीति यः सम्यक् ज्ञापयितुं करेण विलसन्मन्थानमन्येन च रम्यं धाम ददन्महेशरजतग्रामश्रियोऽलङ्कृतिः कर्मन्दीश्वरभक्तिबन्धनवशः प्रीतोऽस्तु कृष्णप्रभुः। पूर्वेऽपि कर्दमपराशरपाण्डुमुख्या यत्सेवया गुणगणाढ्यमपत्यमापुः तं पूर्णसद्गुणतनं करुणामृताब्धिं नारायणं कुलपतिं शरणं व्रजेम। पवित्रं पाजकक्षेत्रं को न सेवेत कोविदः सत्यलोकेश्वरः प्राणो यत्रावतरदुत्सुकः परश्वधनुर्बाणगदातीर्थोपशोभिते गिरौ यत्र सुतप्रेम्णे वास्ते नित्यं हरिस्वसा रघुपौकालीयमथुनो सुविठ्ठलो सूकरं नृसिंहं च अन्यं विठ्ठलं गणितमशिष्ये पूजितां नमामि सदा आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। प्रातः प्रभृति सायान्तं सायादिप्रातरं तथा यत्करोमि जगन्नाथ ततस्तु तव पूजनं प्रातःकालादिकं कर्म नित्यं नैमित्तिकं तथा केशवाराधनार्थाय करिष्येऽहं तवाज्ञया मयि स्थितो मदङ्गेषु स्वतन्त्रो व्याप्तवान् हरिः सर्वशः स्वात्मतन्त्रो मां स्वेच्छया वर्तयत्यजः स्वात्मनस्तस्य पूजा स्युः मनोवाक्कायरुत्तयः ममैता इति कर्ताकम् उद्देश्यं च हरिं स्मरेत् स्वामिन् दासोऽस्मि ते नित्यं प्रियं ते करवाण्यहम् अप्रिये भवतो नाथ मायान्मे मयादिकम् आराध्यसे प्राणभृतां प्रणेत्रा प्राणाधिनाथेन समीरणेन नारायणज्ञानसुखैकपूर्णः स्वामिन् मम श्रीरमणप्रसीद सर्वेन्द्रियाभिमानिस्थ मुख्यप्राणस्थ विष्णुना प्रेरितश्रीशतुष्टर्थं करिष्ये कर्म चाखिलं तत्र तत्र स्थितो विष्णुः तत्तच्छक्तिप्रबोधयन् एक एव महाशक्तिः कुरुते सर्वमञ्जसा
द्रव्यं कर्म च कालश्च स्वभावश्चेतना धृतिः यत्प्रसादानि मे सन्ति न सन्ति यदुपेक्षया उत्पत्तिस्थितिसंहारा नीतिर्ज्ञानमावृतिः बन्धमोक्षो च पुरुषाय तस्मात् स हरिरेकराट् नित्योत्सवो नित्यदानं नित्यश्रीर्नित्यशो जयः येषां हृदयस्थो भगवान् मङ्गलायतनो हरिः आसीनस्य शयानस्य तिष्ठतो रजतोऽपि वा रमस्व पुण्डरीकाक्षा नृसिंहहृदये मम करावलम्बनं देहि श्रीकृष्णकमलेक्षण भोपङ्कार्णवे घोरे मज्जतो मम शाश्वता त्राहि त्राहि जगन्नाथ वासुदेवाच्युताव्यया मां समुद्धर गोविन्द दुःखसंसारसागरात् यः सर्वगुणसम्पूर्णः सर्वदोषविवर्जितः प्रीयतां प्रीतये वालं विष्णुर्मे परमसुहृत् शरीरचेष्टापि मम प्रणामः स्तुतिस्तु वागीन्द्रेरुत्तिरस्तु सर्वात्मना रुत्तिरुणस्मृतिस्ते सर्वं त्वदाराधनमेव भूयात् अक्रूरवरदा जामिळवरदाम्बरीशवरदा हल्यावरदा ध्रुववरदा पाञ्चालिवरदा मुचुकुन्दवरदा रुक्माङ्गदवरदा उद्धवप्रिया नारदप्रिया पाण्डवप्रिया पार्थसारथे अनाथरक्षकापद्बान्धव दीनबन्धो दयासिन्धो मामुद्धर उद्धर उद्धर लक्ष्मीर्यस्य परिग्रहः कमलभो सूनुर्गरुत्मान्द्रतः पौत्रश्चन्द्रविभूषणस्सुरगुरोः शेषश्च शय्या पुनः ब्रह्माण्डं वरमन्दिरं सुरगणाः यस्य प्रभो सेवकाः सत्रैलोक्यकुटुम्बपालनपरः कुर्याद्धरिर्मङ्गलम् ब्रह्मा वायुगिरीशेषगरुडा देवेन्द्रकामो गुरुः चन्द्रार्को वरुणानलो मनुयमो वित्तेश विघ्नेश्वरो नासत्यो निरुतिर्मरुद्गणयुताः पर्जन्यमित्रादयः सस्त्रीकासुरपुङ्गवाः प्रतिदिनं कुर्वन्तु नो मङ्गलम् विश्वामित्रपराशरोर्वभृगवो अगस्त्यः पुलस्त्यः क्रतुः श्रीमानत्रिमरीचुचथ्यपुलः शक्तिर्वसिष्ठोऽङ्गिराः माण्डव्यो यमदग्निगौतमभरद्वाजादयस्तापसाः श्रीमद्विष्णुपदाम्बुजैकशरणाः कुर्वन्तु नो मङ्गलम् मान्धातानभुजोऽम्बरीशसकरो राजा पृथुर्हैहयः श्रीमान् धर्मसुतो नलो दशरथो रामो ययातिर्यदुः इक्ष्वाकुश्च विभीषणश्च भरतश्चोत्थानपादध्रुवौ इत्याद्या भुजभुजाश्च सततं कुर्वन्तु नो मङ्गलम् श्रीमेरुर्हिमवांश्च मन्दरगिरिः कैलासशैलस्तथा माहेन्द्रो मलयश्च विन्ध्यनिषधो सिंहस्तथा रैवतः सह्याद्रिर्वरगन्धमादनगिरिर्मैनाकको मन्तको इत्याद्या भूधराश्च सततं कुर्वन्तु नो मङ्गलम् गङ्गा सिन्धु सरस्वती च यमुना गोदावरी नर्मदा कृष्णा भीमरती च फल्गुसरयो श्रीगण्डकी गोमती कावेरी कपिला प्रयागकिटिजा नेत्रावतीत्यादयो नद्यः श्रीहरिपादपङ्कजभुवः कुर्वन्तु नो मङ्गलम् वेदाश्चोपनिषद्गणाश्च विविधाः साङ्गापुराणान्विताः वेदान्ता अपि मन्त्रतन्त्रसहिता तर्कास्मृतीनां गणाः काव्यालङ्कृतिनीतिनाटकयुताः शब्दाश्च नानाविधाः श्रीविष्णोर्गुणनामकीर्तनपराः कुर्वन्तु नो मङ्गलम् आदित्यादिनवग्रहा शुभकरा मेषादयो राशयो नक्षत्राणि संयोगकाश्च तिथयस्तद्देवतास्तद्गणाः मासाब्दाऋतवस्तथैव दिवसा सन्ध्यास्तथा रात्रयः सर्वे स्थावरजङ्गमाः प्रतिदिनं कुर्वन्तु नो मङ्गलम्
इत्येतद्वरमङ्गलाष्टकमिदं श्रीराजराजेश्वरीणाम् आख्यातुं जगतामभीष्टफलदं सर्वाशुभध्वंसनम् माङ्गल्यादिशुभक्रियासु सततं सन्ध्यासु मायः पठेत् धर्मार्थादिसमस्तवाञ्छितबलं प्राप्नोत्यसो मानवः तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपते तेऽङ्घ्रियुगं स्मरामि।